तथा सिंहासमधुपद गजकुम्भाधरिस्ता बाहुयुधन युधे त्रेणोषितचारणा युधमानो तथस्तौ दासमानकर्महीं गतौ युधादेशनिरब्ध भारतारुणैः ततो वेगात्मकप्राणशिरश्चामरस्मृतकरामरचरणे देव्या शीलाविषादिभिरता तन्त्रमुषितलैशैव करालचनिपातितः देवीकृतकदापादचूर्णयामाचोदतं विराशकलं निधि पालनमानितमृतान्तकम् उग्रासमुग्रवीरं च तदैव्यामानं तिरेण जगान परमेश्वरी बिडलशासना गायत्पादयाम सवै शिरा दुर्धरं धर्मकं चौपशरिणि निमक्षं एवं संक्षीयमाणितु स्वसे हरण गुरुचिपरान बलांगुलदटाचार्य जंगाभ्यंश विज्ञान काचित अपरान्नादन ब्रह्मणे च निश्वास भवनेनान पाद्यामस भूतले पाद प्रमदा निगमवेदावत सौसुरा सिंहमन्तु महादेव गोपं चक्रतोम्बिका सोऽपि गोपान् महावीर गोषुणमहीतला सिंहवच जीवचरणार्थ वेगवर्णमिक्षुण्ण महितसुशीरत लंगुलत शाब्दि प्लाव्यं सर्वतः त्वत्सिंहविन्नाजा गण्डमगणयुर्गणा श्वासनिरासशुशो निवेदनमसोचलः इति कृत्समात्मादमुपदन्त महासुरं विश्वासचण्डिकागोपं तथा तथा करोत् सा जीविता तस्य वैभाषं तमोमहासुरं तथाजमायशं रूपं सोऽभिवृतमावदे तथा सिंहः वत्सद् देवतसामिका चिराजन्यतात्पुरुष कडपन्दृशद तथैवाश पुरुषं देवी चिचण्डिचायकैकदं कर्चर्मणा सदा सदा प्रभुर्मागजः कर्णजमहासिंहं तं च कर्ष च तुकर्षतसुकरं देव निर्गृह्णत ततो महासुरं भूयो मांसं देव शोभयामास त्रिलोक्यं सचराचरम तथा कृता जगन्माता चंडिका भानुमधुपुनपुनचैव जहासारुणलोचना ननर्दजासुरः सोऽपि बलविर्मधुत्ततः विषाणाभ्यां च जिक्षेप चण्डिकां प्रतिभूधरान् सहसाजतां प्रेतां चूर्णयन्ति श्रुतग्रीवाचितं मधुधूत मुगरागाकुलाक्षरं देवीवाच कर्ज कर्षणं मूढा मधु यद्व्याम्यं मया त्वैव तेतरेव ऋषिरुवाच एवं मुक्ता समुत्पद्य सारुणातं महासुरं पादेनाक्रम्य सण्ठेत चूरेण मताड्य तथा सोऽपि पदाक्रान्तस्यादिनिष्कान्तः आदिनिष्क्रान्त एवासीत् दिव्यवीरणसंवृतः आर्धनिष्क्रान्त एवासीत् मानव महासुरः तयामासना दिव्यसरचित्वा निपातितः तथवा कृतं देवं सर्वं देवते सनिमनाशदात् हर्षं च परं जग्मु सकला देवतागणातुष्टुपुष्टं सुरां देवी दिव्यमहर्षिभिः चकुर्गन्धर्वपत्योर्नृत्यचाप्सुरोगणः ॐ स्वस्ति मार्गण्य प्रणसावणिकमनुदेवी महात्महिषासुरमोजनां तृतीयोत्सव श्रीदुर्गार्पणमस्तु। ध्यानम् ॐ कालाभ्राभां कडाचैरकुलपदां मौलिबद्धेन्दुरेखां शङ्खं चक्रं कृपाणं त्रिशकं वहन्तीं त्रिनेत्रां सिंहस्कन्धादिरूढां त्रिगुणमखिलं तेजसा पूरयन्तीं ध्याये दुर्गां जयाख्यां त्रिपरिवृतां सेवितां सत्यकामैः। ॐ ऋषिरुवाच शक्रादयः सुरगणा निहितातिवीर्ये तस्मिन् दुरात्मनि सुरारिबले च देव्या तां दुष्टुभो प्रणतिनम्रशिरोधरांसा वाग्भे प्रहर्षपुलकोद्गमचारुदेह देव्या यया तदमिदं जगदात्मशक्त्या निःशेषदेवगणशक्तिसमूहमूर्ध्य तामम्बिकामखिलदेवमहर्षिपूज्या भक्त्या नतात्म विदधातु शुभानि सान यस्या प्रभावमतुलं भगवानन्दो आहर च नहि वक्तुमलं बलं च सा चण्डिकाखिल जगत् परिपालनाय नाशाय चाशुभभयसमतिं करोतु या श्री स्वयं सुकृतिनां भवनेश्वलक्ष्मी पापात्मनां हृदया हृदयेषु पुन्ति श्रद्धा सदां कुलजना प्रभुभसलजा तां तां नतास्म परिपालयते रूपमचिन्तमेद किं वीर्यमसुरक्षयकारिभूरि किं चाहवेषु चरितानि तवाद्भुतानि सर्वेषु देव्यसुरदेवगणादिकेषु हेतो समाजगदां त्रिगुणापि दोषे न ज्ञायसे हरिहरादिभिरप्यपार सर्वाश्रयाखिलमिदं जगदंशभूत मम व्याकृता हि परमा प्रकृते स्वमाद्य यस्या समस्तसुरदा समुदीरणेन तृप्तिं प्रयाति सकलेषु मखेषु देवी स्वाहा शिवे पितृगण स च तृप्तिहेतु रुच्चार्यसे त्वमत एव जनैः स्वधा च या मुक्तिहेतुरविचिन्त्य महाव्रता त्वामभ्यस्यसे सुनियतेन्द्रियचत्वसरि मोक्ष। मोक्षार्दिभिर्मुनिभिरस्तसमस्तदोषैः विद्यासि सा भगवते परमा हि देवी शब्दात्मिका सुविमिलर्गजुषां निदान मुन्गीत रम्यपदपाठवतां च साना देवी त्रयी भगवती भवभावनाय वादाय सर्वजगतां परमार्तिहन्त्रि मेधासि देवी विदिता किल शास्त्रसारा दुर्गासि दुर्गभवसागरनूरसङ्गा श्रीकैटभारे हृदयैककृताधिवासा गौरी त्वमेव शशिमौलिकृता प्रतिष्ठा ईषत् सहासममलं परिपूर्णचन्द्र बिम्बानुकारिकनकोत्तमकान्तिकानम् अत्यद्भुतं मातरुषा तथापि भक्त्रं विलोक्य सहसा महिषासुरेण दृष्ट्वा तु देवि कुपितं भृगुटीकराल मुद्गच्छशाङ्कसदृशच्छफियन्न सन्ध्य प्राणान् मुमोच महिषस्तदतीव चेत्रं कैर्जीव्यते कुपितान्तकदर्शनेन देवी प्रसीद परमा भवती भवाय सद्यो विनाशयसि कोपवदे कुलानि विज्ञातमेतदधुनैव यतस्तमेतन् नीतं बलं सुविफलं महिषासुरस्य ते संवदा जनपदेषु धनानि तेषां तेषां यशांसि न च सीदति धर्मवर्ग धन्यास एव निवृतात्मजभृत्यदारा येषां सदाभ्युदयदा भवति प्रसन्ना धर्म्याणि देवि सकलानि सदैव कर्म न्यत्राधृतः प्रतिदिनं सुकृति करोति स्वर्गं प्रयाति च ततो भवति प्रसाद लोकत्रयेऽपि फलदाननु देवी तेन दुर्गे स्मृता हरसि भीतिमशीषजन्तो स्वस्थ स्मृता मतिमदेव शुभं ददासि दारिद्र्यदुःखभयहारिणि स्वदन्न सर्वोपकारकरणाय सदार्धचित्ता हतैर्जगदुपैति सुखं दतैते कुर्वन्तु नाम नरकाय चिराय पापं सङ्ग्राममृत्युमधिगम्य दिवं प्रयान्तु मत्वेति नूनमहितान् विनिहंसि देवि दृष्ट्वैव किं न भवति प्रकरोति भस्म सर्वासुरा नरिषु यत्प्रहिनोषि शस्त्रं लोकान् प्रयान्तु रिपवोऽपि शस्त्रपूता इत्थं मतिर्भवति तेष्वभितेति साध्वी खड्गप्रभानिकरविस्फुरणैस्ततोऽग्रे शूलाग्रकान्तिनिवहेन दिशोऽसुराणां यन्नागता विलयमंशुमदिन्दुखण्ड योग्याननां तव विलोकयतां तदेन दुर्वृत्तवृत्तशमनं तव देविशीलं रूपं तव चिन्तमतुल्यमन्ये वीर्यं जहन्त्रिहितदेव पराक्रमाणां वैरीष्वपि प्रकटितैव दया त्वयेदं केनोपमा भवतु तेस्य पराक्रमा स रूपं च शत्रुभयकार ते कृपौ समरनिष्ठुरता च दृष्टा त्वयि एव देवि वरदे भुवनत्रयेऽपि त्रैलोक्यमेतदखिलं रिपुनाशनेन त्रातं त्वया समरमूर्धनि देवि हन्त्वा नीता दिवं रिपुगणा भयमाभ्यपास्त भस्माकमुन्मदसुरारिभवं नमस्ते। ऋषिर्वाच एवमस्तासुरैर्दिव्यैः कुसुमैः नन्दनोद्भवैः अर्चिताजितां धात्रे तथागन्धानुलेपनैः भक्तां समस्तैस्त्रदशैर्दिव्यधूपधूपिता प्राप्रसादसुमुखे समस्तान् प्रणतान् सुरान् देव प्रियतां दृशा सर्वे तस्मद्विवाञ्छितं देवौचो भगवता कृतं सर्वं न किञ्चिदवशिष्यते यदि यं नियतः शत्रुरस्माकं महिषासुरः यदि चापि रोधेय स्वयास्माकं महेश्वरी संस्मिता संस्मिता त्वं नो नियतः परमापद यश्चमर्थस्तवैरेभिः त्वां स्वच्छमलानने तस्य वित्तर्देभिर्धनधाराधिसम्पदां विद्यास्मत्प्रसन्ना त्वं भवेता सर्वदाम्बिके। ऋषिरुवाच। तूर्धेदात्मनः तदित्युक्ता भद्रकाली भुवान्तरितानिव एतद्गतं सदा पुरा देवी देव शरीरेव जगत्रेतस्नि पुनश्च गौरी देहा सा समुद्भूता यथा भव तथा दुष्टदैत्यानां तथा शुम्भयोः लक्षणा च लोकानां देवानां तच्छृणुसमयाख्यातं तावत् कथयामि ते। ह्रीं ॐ स्वस्ति मार्कण्डे मन्वन्तरे देवी महात्मे शक्तातिस्ते नाम चतुर्थोत्सव श्रीदुर्गार्पणमस्तु। ॐ षष्ठी उत्तरचरितस्य रुद्रषि महासरस्वती देवता अनुष्टुप् छन्दः भीमाशक्ति ब्राह्मणी बीजं सुरतत्वं सामवेद स्वरूपं महासद्भित्यर्थे उत्तरचरित पाठे विनियोगः। ॐ घण्टाशूलहलां शङ्खमुसुकले चक्रं धनु सायकं हस्ताब्जे दधिं घनान्तविलषक्षीतां सुतुल्यप्रभां गौरीदेह समधोदां त्रिजगदामाधारभूता महापूर्वामत्र सरस्वतीमनुभजे शुम्भादिदैत्यार्दिनीं। ॐ क्लीं ऋषिरुवाच पुरा शुम्भनिशुम्भाभ्यामसुराभ्यां सजीपतेः त्रैलोक्यमेकभागा च मदबलाश्रयात् ताभ्यं सुहृदां तत्त्वतिकारं तदन्तमं गौवीर्मध्याम्यं च चक्रार्थे भ्रूणस्य च दाभ्ये भवनर्तिं च चक्रदुर्वाणि कर्म जतो देवा विनर्धूता प्रश्नजवराजिता दाधिकारदशास्ताभ्यां सर्विनाकृताः महासुराभ्यां तां देवी संस्मरत्यपराजितां तस्यास्माकमरोदत्तो तदापत्सु स्मृता किल भवतां नाशयिष्यामि दक्षिणात् परमापदः इति कृत्वा मतिं देवा हिमवन्तं नगेश्वरं जगमुस्ततो देवी विष्णुमायां तुष्टो देवावजोः। नमो देवे महादेवे शिवाय सततं नमः। नमः प्रकृते भद्राय निता प्रतास्मदां रौद्राय नमो नित्याय गौर्ये धात्रे नमो नमः। ज्योत्स्नाय चेन्दुरूपिण्ये सुखाय सततं नमः। कल्याणे प्रतां वृद्धे सिद्धे कुर्मो नमो नमः। नैरते भवतां लक्ष्मी शर्वाणीते नमो नमः। दुर्गाय दुर्गपाराय सारे सर्वकारिण्ये ख्यातदेवी कृष्णाय धूम्राय सततं नमः। अधिसौम्याधिरुद्राय नदातस्यै नमो नमः। नम जगत्प्रतिष्ठाय देवी कृते नमो नमः। देवी सर्वभूतेषु विष्णुमयशब्ददा नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु चेतनित्यभिधीयते नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु बुद्धिरूपेण संस्था नमस्तस्यै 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 नमो नमः। नमस्तस्यै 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 नमो नमः। या देवी सर्वभूत लज्जारूपिणी संस्था नमस्तस्यै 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 नमो नमः। देवी सर्वभूतेषु वृत्तिरूपेण संस्था नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु स्मृतिरूपेण संस्था नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु दयारूपेण संस्था नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु तुष्टिरूपेण संस्था नमस्तस्यै नमस्तस्यै नमो नमः। या देवी सर्वभूतेषु मातृरूपेण संस्था नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु भ्रान्तिरूपेण संस्था नमस्तस्यै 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 नमो नमः। इन्द्रियाणामधिष्ठातृभूतानां जागलेषु या भूतेषु तत्तस्यै व्याप्ति देवी नमो नमः। इन्द्रजितरूपेण या कृत्स्नात् मे वेदव्याप्तिता जगत् नमस्तस्यै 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 नमो नमः। सदासुरैः पूर्वमभीष्टसंशया तथा सुरेन्द्रेण दिनेषु सेव्यता करोतु सा न शुभहेतुरेश्वरि शुभानि भद्राणि विहन्तु चापद। या साम्प्रतं ज्योतिदयिताभिदै रस्माभिरीशा च सुरैर्नमस्यते या च स्मृता तत्क्षणमेव हन्दिन सर्वापदो भक्तिविनम्रमूर्तिभिः। ऋषिरुवाच एवमसवादयुक्तानां देवान् पार्वती नादमभ्यायोतो ये जानव्यानिप्रन्दन सा प्रवितांसुरान् सुब्रुवद्भिः। शरीरकोशतस्यास्या समुद्भूता ब्रवीचिव सूत्रमयितगृहे शुम्भते देवे समेते समरेण शुम्भेन पराजितैः शरीरकोशादतस्याः पार्वता शताम्बिका कौशिकेति समस्तेषु तद्लोकेषु गीयते तस्यामेकदायां तु कृष्णावत्साय पार्वते कालिकेति समाख्याता हिमाचलगताश्रया ततोऽम्बिकां परं रूपं विभ्राणं सुमनोहरं ततश्चण्डमुण्डच प्रतिशुमनिशुमयोः ताभ्यां शुभाय चाख्यातातीव सुमनोहरागाभ्यासि महाराज भासयन्ति हिमाचलं दैवता स्वचिद्रूपं हृष्टं केनचित्त्वं ज्ञायतां ग्राप्स्यसे देवी गृह्यतां च सुरेश्वर श्रीरत्नमति चार्वङ्गे द्योतयन्ति दिशा चादुषति दैत्यतां भवान् द्रष्टुमर्हति यानि रत्नानि मणियोगजाश्वादिनिमे प्रभो त्रैलोक्ये तु समस्तानि साम्प्रतं भान्ति ते गृहे ऐरावतसमानि तु गजरत्नपुरन्द्रात् पारिजाततरुषायं दधै भूजै श्रवाहय विमानम्। वरो या पुरासीत् प्रजापतेः मृत्युरुत्कान्तदा नाम त्रैलोक्यमखिलं मम देववशानुगः यज्ञभागानमहं सर्वानुभाषणानि पृथक् त्रैलोक्ये वरत्नानि मम वशानुषेतः तथैव गजरत्नं च देवेन्द्रवाहनं क्षीरोदमदनोद्भूतमश्वरत्नमामरैः ऊचैस्तवसङ्गं तद्वणिपथसमर्पितं यानि चान्यानि देवेषु गन्धर्वेषु स्वर्गेषु च रत्नभूतानि भूतानि तानि मह्येव शोभने भूतां तां देवी लोके मन्यामह्यं सा तस्मानुपागच्छ यतो रत्नभुजो वयं मां वामानुजं भावि निशुम्भमुर्विक्रमं भजतं चञ्चलापाके रत्नभूतासि वयद परमैश्वर्य मधुरं प्राप्स्यते मत्परिग्रह एतद्बुद्धा समालोच मत्परिग्रहतां व्रज ऋषिर्वाच इत्युक्त्वा सदा देवी गम्भीरान्तिस्मिता जगौ दुर्गा भगवती भद्रा येदं धार्यते जगत् देव्युवाच सत्यमुदं दयानाथरमद्या किञ्चिद्वयदितं त्रैलोक्याधिपति शुम्भो निशुम्भजा पितादृश किं त्वत्रेति प्रतिज्ञातं विन्दाय तद्कृते गतं श्वेतामल्पबुद्ध्यता प्रतिज्ञाया कृता पुरा यो मां जयति सङ्ग्रामे यो मे दर्पं विभवति सुयो मे प्रतिबलो लोके स मे भर्ता भविष्यति तथा गच्छतो शुम्भोदर निशुम्भो वा महासुरा मां जित्वा किं चरण्यात्र प्राणं गृह्णातु मे लघु धूतुवाच अवलिप्तासिमैवं तं देवी ब्रूहि मा कृतः त्रैलोक्यकापमातिष्ठ दग्रेषु निशुम्भयोः अन्येषामपि देवानां अन्येषामपि दैत्यानां सर्वे देवा नमयुधि तिष्ठन्ति सम्मुखे देवी किं पुनस्त्रित्वमेकिका इन्द्राद्या सकला देवा चतुर्येषां न संयुगे शुम्भादीनां तेषां श्रीद्वयसि सम्मुखं सा त्वं गच्छ मे भोक्ता पाशं शुम्भयोः एषा निवृद्धोता गौर्वा मा गमिष्यसि देव्योवाच एवमेतद्बलिशुम्भो निशुम्भच्च देवीरिवान् किं करोमि प्रतिज्ञामि धनालोचिता पुरा सा त्वं गच्छ मयोक्तं ते यदि तत्सर्वमादृताः तदा चक्षासुरेन्द्राय स च युक्तं करोतु। ॐ स्वस्ति श्रीमार्कण्डेयपुराणे सावर्णिके मन्वन्तरे देवी महात्म्ये देव्यादूतसंवादो नाम पञ्चमोत्सव श्रीदुर्गार्पणमस्तु। ॐ ध्यानम् ॐ नागाधीश्वरविष्टरामणिपनोदं सूरुरत्नावली भास्वदेहलदां दिवाकरनिभां नेन्द्रन्द्रयोद्भासितां मालाकुम्भकपालनीरजकरां चन्द्रादचूडां परां सर्वज्ञेश्वरभैरवाङ्निलयां पद्मावतीं चिन्तये। ॐ ऋषिरुवाच इत्याकणमचो देव्या स दूतो मर्षपूरिता समाच समागम्य दैत्यराजा विस्तरात् तस्य दूतस्य तद्वाक्य कन्या स्वर्रार्ततः चक्रोधप्रादित्यानमधिपं धूम्रलोचनं हे धूम्रलोचना श्रुत्वं स्वसैन्यपरिवारिता बलादुष्टां केशा कसन्विफलां तत्परित्राणदा कचिदति भूतिश्रीपरः सः हन्तव्यो मरो वापि गन्धर्वेव। ऋषिरुवाच तेन किं शीघ्रं स दैत्यो धूम्रलोचनः तदा षष्ठासहस्राणामसुराणां धृतं ययौ सा दृष्ट्वा तां ततो देवीं तूयिना जलसंसदां जगादोच्चैः प्रिया हेति मूलं शुम्भयोः न चेत् प्रीत्याद भवति मद्भर्तारं पश्यति ततो बलानयामेष गिरिशाकषणमेवलां देव्युवाच दैत्येश्वरेण रहितो बलवान् बलसंवृतः बलानयसि मां विवं तदा किं ते करोम्यहं। ऋषिरुवाच इत्युक्तसोऽभ्यधावत्तामसुरो धूम्रलोचनः हुङ्कारणेव तं भस्म सचकारम्बिका ततः आतक्रुद्धं समासैन्यमसुराणां तदाम्बिका भवशैकैः तदा शक्तिपरस्वतैः ततो दुत्सटगोपात् कृत्वा नादं शुभैरवं पपादासुरसेनां सिंहो दिव्या स्ववाहनः काञ्चित् गर्भप्रहाण दैत्यानासेन चाभरण आक्रमचादरेण अन्यान् स जगान महासुरान् केषाञ्चित् वार्यामासनके कृष्णानि केसरे तथा दलप्रहारेण शिरांसि कृतवान् वृदाक् विच्छिन्नबाहुचरिचा गतास्दिनं तथा परे बहुचरुदिनं घोषाधन्येषां धूतकेसरः क्षणेन तद्बलं सर्वं जयं निधं महात्मना तेन केसरिणा देव्या वाहनते गोपिना श्रुत्वा तमसुरं देव्या नेदं धूम्रलोचनं बलं च चेतं कृष्णं देवी केसरिणा तथा चुकोपदित्याधिपति शुम्भ स्मृताधरा आज्ञापयामास चण्डमुण्डौ महासुरौ हे चण्ड हे मुण्ड बलैर्भवभिः परिवारितौ तत्र गत्वा च सा समानीयतां लघु विशेषवाकर्षबद्ध्वा विदेवा संशयुधिः तथा शेषायुधैः सर्वैरसुरैर्विजयन्तां तस्यां मदां दुष्टां सिंहे च परिपादते शीघ्रमागम्यतां बद्ध्वा कृत्वा तां मदाम्बिकां मार्गणे सामान्य किं मन्मन्त्र देवी महात्म्ये शुम्भ निशुम्भसेनान्य धूम्रलोचन मोक्षो नाम षष्ठोत्सव श्री दुर्गार्पणमस्तु। ध्यानम् न्यस्तैकाङ्घ्रिं सरोजे शकलधरां वल्लकीं वादयन्तीं कालाराबद्धमालां नियमन्ते विलसज्जोलिकां दग्धवस्त्रामातङ्गं शङ्खवदनं मधुरमधुमदां चित्रगोद्भासि बालां जो ऋषिरुवाच आज्ञाप्तास्ते ततो दैत्या चण्डमुण्डपुरोगमा चतुरङ्गबलोपेतायुरपितदायुधा तर्षु ततो देवी च दासं विस्तां सिंहस्योपरि सिंहे मतिकाञ्चने ते दृष्ट्वा समाधौ मधुमगचरुद्धा अग्रजापासधरा तदास्थाने तत्समीपगाः तदा गोपमुचका रुचिरम्बिका। भैरव अतिविस्तारवदना जीवरण बीजनां ब्रह्मज्ञानरेतनेन नादपुरति मुखासाविगणपतिता माधुरान् सैनिधतुसारिणभक्जन्त्वद्बलं पाशनिग्राङ्कुशराहियोधघण्टा समाधे हस्तेन मुखे शेवारणाल् तथैव योधं तथैव योधं दुर्गैरथमरथिना सह ऋषिविदवक्त्रे दर्शने चैव यन्ति भैरवमेकं चक्रः केशु कृपयं जापरमादिनाक्रम चैवन्यमूर्धान्यमुभोदयात् तैर्मुदनशस्त्राणि महस्राणि तथा सुरैः मुखेन चिरारुषा दर्शने मदान्यपि मरणतद्बलं सर्वमसुराणां तदात्मनां मदाभयजान्यनाजातानि तथा हसिनाजनिता केचित् केचित् कृपादाडिता जगमविनाशमसुरा दन्ताग्रव्यदाशरणबलं सर्वसुराणां समात्मं दृष्ट्वा च विद्युद्रावतां कलिमतिभीषणां धर्मर्षेण महाभीमेर्विमाचिन्तमासं च मुण्डा शिवदशस्त्रशतानि च गणनेकानि विश्वानि धनुकं वीरधरं सुमानुगणोदरं ततो जाचतुर्षा भीमं भैरवनादिनिकालिकराल भक्तान् दर्शदशनोज्ज्वला उदाचमासि मम देवीं जडमधावता कृत्वा चासुकशिशुगतिरसेनासिनाजना पादं मुण्डं च सुमहावीर्यं दिशो बीजव्याधनां शिरचण्डस्य काले च कृत्वा मुण्डमेव च प्रापचण्डहासमिश्रमभेदचण्डिका मया तवात्रोपरितौ चण्डमुण्डो महापशो युध्यगे स्वयं शुम्भं शुम्भं च निशसि ऋषिरुवाच तावानि तु दृष्ट्वा चण्डमुण्डो महासुरौ उवाच कालीं च कल्याणी ललितं चण्डिकावचः यस्मात् चण्डं च मुण्डं च गीत्वा तं भागता चामुण्डितो लोके ज्ञाता देवशसि। ॐ स्वस्ति तुया गया द्वारिधाममाज्ञत्यागपसुरपति शुम्भो भैरवशासनार्जगा महासेन सुरेस्त्रै भविरुद्धः आयान्तं चण्डिका दृष्ट्वा तत्सैन्यमतिभीषणां जास्वनीः पूर्यामाश धरणी गगनान्तरं ततः सिंहमानादमति विकृतवान् घण्टासुरनन्दनादममिका च वृणितधनुजासिंहघण्टानन्दप्रतिमुखगणाधर्भीषणे काले जिज्ञेपदारिधारणा तां चतुर्थ्यं देवी सिंहसदा काले सर्वोषैः परिवारिताः एतस्मिन्नन्तरे भूविनाशाय सुरदिविषां भवायामरसिंहानमतिवीरबलान्विता परमेश विष्णु नाम तदैन्दस्य शक्तया निष्क्रम्य तद्रूपचण्डिकां युज्यस्य देवद्रूपं यदा भूषणवाहनं तद्वदेव तदक्षी हंसयुग्मान् अग्रे शाक्षुतकमण्डलो अयत ब्रह्मणशास्त्रे ब्रह्माणि सपदीयते माहेश्वरी विषारूढा शिशूलवरधारणे माहि बल्या प्राप्ता चन्द्रिका योजना कौमारी रक्तहृदा च मयूरवरवाना योद्धुमभ्याययौ दैतानम्बिका गुरूपिणी तथैव वैष्णवी शक्तिगुणोपरि संस्थिता शङ्खचक्रगदा शाङ्गघटघस्ता विपायौ यज्ञावरामतुलं रूपं या विरतो हरे शक्तिसभ्यायौ तत्र वाराहिं विप्रतीतनुं नारसिंहे। नृसिंहस्य प्रति सदृशमपु प्राप्ता तस्राक्षे प्रक्षिप्तनक्षत्रसन्निधिः वज्रहस्ता तदैवेन्द्रराजगजरो वज्रदा प्राप्ता सहस्रनयना यथा शक्तिदेवसा तथा प्रभृतस्ताभिरीशानुषदेवशक्तिभिः हन्यन्तामसुरा शीघ्रम् अमृत्या चण्डिकान्ततो देवशरीरातु विनिष्कान्ता देवीषणा चण्डिका शक्तिरत्युक्ता शिवश्रद्धनादता सा च सुमनचटिलमीशानजिता तु ततं गच्छन् भगवान् शुभार्षं शुम्भयोः ब्रूष्मन् शुम्भं च दानवतिगर्भितो ये जाने दानवासुतमुपस्थिताः त्रैलोक्यमिन्द्रो लभतां देवा सन्तो विर्वजाः यूयं प्रयातपातां येति जीवितमच्युता बलाबले पादोच्चेद्बन्धो इति काञ्चना तथा कृतदिव्यन्तो मच्छिवा पश्यतेन वः ततो यतो नियुक्तो दत्तेन तदा दिव्या शुभा स्वयं देवदूती लोकेऽस्मिन् सा सा ख्यातिमागता देवसुता जो दिव्या सर्वागता ममासुर महासुर पुरिता तथा प्रथमेवाशक्तिर्षिविष्णुविष्णुदामर्षास्तां देवी मुरार्यः सा जातान् प्रहितान् बाणान् शूलशक्तिः परश्वता चिचेर्चिलीयात्माधर्मोदे महेश्वरि तस्या कृतदाकाले शूलपादविदारितान् खट्वाङ्गपदान् जारन् कुर्वति वज्रता कमणो जलाक्षेप धातवीरान् भवतौ ब्रह्माणि चक्रो शत्रुनेन स्म धावति मांसरति शूलेन तथा जगणेन वैष्णवे पादेन शतशोदित्यानुवापितुर्दारिता पृथिव्यामधिरोगवर्षिणा तुण्डप्रहारविध्वस्ता संसाग्रहितवयसा वाराहमूर्त्यानपदं चक्रेण च विदारिताः नगैर्विदारितार्जान्यां भक्ष्यन्ते मासुरा नारसिंहराजनाथवडतिकम्बरा चण्डाटहासरसुराः शिवदूतेव दूषिता मयि पृथिव्यां दिदां स यदा यदि मदिनं क्रुद्धं मर्दयन्तं आसुरं तिष्ठा विपायर्विविधैर्नेश्वरदैवारि सैनिका बालयानपरांसे दृष्ट्वा यत्यान् मातृगणार्थान् युधमाय कृतवरतिबीजो मासुरारतिबिन्दो यदा भूमपतयतः समुत्पतति मेदिनां तत्प्रमाणदासुरा युधशक्तिमासुरः तथा सेन्द्रियवज्रेण शक्तिबीजमाताडयदकुलशयनाथस्याशुपशुश्रावशोणितं समूतस्तु सतो योद्धा तद्रूपा तत्पराक्रमः यमन्तपिता ससहस्रात्रिबिन्दवः तावन्तपुरुषा जातः तद्वीर्यबलविक्रमा तेजाविदुः सदरपुरुषार्थम्भवाः सामां सामातृभिर्दुग्रशसपादादे भीष्णाम्बलस्य वज्रपादेन च तमस्य शिरोहितः अवाहरतं पुरुष ततो यथा सहस्रश वैष्णवी समरे चेन वज्रनामजगानः गदया घटिताडियामजेन्द्रे तमसुरेश्वरं वैष्णवचक्रभिन्नसहस्रावसमहेश्वरसहस्रशकतव्याप्तं तत्प्रमाणेन महासुरैः शक्तजगानको मारी भारयदासना महेश्वरतिशूलेन शक्तबीजं महासुरं स चापि गदया दैत्य सर्वायवान् पृथक् माद्रिगोपसमाविष्टा रक्तबीजं महासुरः तस्यातस्य बहुधा शक्तिशूलादिभिर्भवेपवाक्तोगस्तेन शंसुरैः सकलं जगत् देव्या भय उत्तमं दानविषण्णांसनां दृष्ट्वा दृष्टिका भ्रासत्वरा उवाच कालं चामुण्डे विस्तीर्णमदनं गुरु मत्स्यसर्पादसम्भवदान् रक्तबिन्दुर्मात्रान् रक्तबिन्दो प्रतिच्युतं वक्त्रेण अन्यवेगिना भक्ष्यन्ति चरणे तदुपन्न एवं दैत्या रक्तो गमिष्यति भक्ष्यमानत्वया चोग्र न चापरे इत्युक्ता तां ततो देवी शूलेन अभिजगानतमुखेन कालचक्रे रक्तबीजशोणितं ततो सावजगानाथ गदया तच्चण्डिकां न चासा वेदनां चक्रे गदा पादोल्कमापि तस्यादस्य देहात् बहुशुस्रावशोणितम् यतस्ततस्तत्र चामुण्डा सम्प्रतीच्छति मुखे समिगदा ये सा रक्तपादान् महांसुरा तां जगदात चामुण्डा भवोत शोणितं देवी शूलिनैरसिभृष्टिभिः। सपपाद महीपृष्ठशस्त्रसंवादा निरक्तश्च महीपालरक्तबीज महासुरा तदसमधुला महापुत्रशानिभ मधुरजातो नरदा संगमदत्तो। ओम स्वस्ति श्री मार्कण्डेय श्री दुर्गार्पणमस्तु। ध्यानं बन्धुककाञ्चनुनिभं रुचिराक्षमालां पाशाङ्कुशौ च वरदां निजबाहुदण्डै बिभ्राणमिन्दुशकलाभरुणं तृणेन्द्र केशमनिशं वपुराश्रयामि। ॐ राजोवाच विचित्रमिदमाख्यातं भगवन् भवतां देव्याचरितमाब्दं ऋतुपितपिताश्रितं भूय चेचाम्यहं श्रोतुं ऋतुबीजनिपाते चकार शुम्भ यत्कर्म निशुम्भजाति गोपनारिशीर्वाच चकार गोपत्रं ऋतुबीजनिपाते शुम्भासुरनि शुम्भजाते श्वनिश्चावे हन्यमानमासेन विलोक्यामशुभोदभवति निशुम्भोदमुखयासुरसेनया तस्याकृतताभिश्वाश्वेषु महासुरासन्दशुठाकृता हुन्दुं देवपायुवाचकमाव्य शुम्भोऽभ्यसुबलेवृतः हन्यन्तुं चण्डिकां गोपतिकृतयुतं मातृवितुतुमतीवासि दिव्यशुम्भयोः सर्वश्रीमति। देवोग्रम यज्ञवर्षतो चिच्छेदास्ताञ्चरान्ताभ्यां चण्डिकासुरद्गृहीतार्यामशङ्गेश्वर शस्त्रोगैरसुरेश्वरौ निशुम्भो निशितं खड्गं चर्म चादाय सप्रभामादार्यमृतसिंहं देव्यवाहन देवाने देवी दुश्चर्मणस्य चिच्छेद चर्म चाप्यष्ट चान्द्रकं जन्ने चरुणि खड्गे च निशक्तिं जिक्षेवसुरः दामाभ्यसुधा चक्रे चक्रे नमिकां गोपाद मातो गोपद्मादो निशम्भोदशूलं जङ्ग्राहदानवः इदां षष्ठिपादेन देवी दज्जापचूर्णेन विद्यात गदां सोऽपि जिक्षेप चण्डिकां प्रति सोऽपि देवी शूलेन भिन्नं सुतमागतवर्षवस्तं तमायान्तं दैत्यपुङ्गवमाहतदेवाणोगिरपाद्यभूतलक्ष्मीनिपते भुवनशुम्भे भीम विक्रमे भ्रातरिसंकृत प्रयुवन्तिममिकां तदात्युच्चैर्गृहीतब्रह्मयुतैः भुजैरष्टाभिरतुलैर्व्यापाशेषं भवौ नमः तमायान्तं समालोक्य देवी शङ्खवाद्य या शब्दं चापि धनुषा चकार तिथु सम्पूर्यामस गगुभो निष्कण्ठासुरेण च समस्तसैन्यां तेजोपतिदायिनाथ सिंहो मानाथ त्यजिते मामदे पुर्यामस गणं गां तथैव दिशो दिशा तथा काले समुद्भवगणं शमामदाढ्यकराभ्यां दण्डनादेन प्राक्स्वनास्तेर्दारासमशिवं शिवदूतिचकार तैः शब्दैरसुरास्त्रे सुषुमगोपरमयोतोऽस्मद्दुरात्मन्तिष्ठति व्याचारामि कायदा यदा जयते वेदं देवैर्काशुम्भेनागते या शक्तिरमुदा ज्वलन्ति भीषण आयान्ति वनिगूटावासानिरस्तमौल्कसिंहनादेन शुम्भस्य व्यातं लोकत्रयादनं नवनीपदे शुम्भमुग्धाञ्जरान्ते शुम्भस्त्रहिताञ्जरांसि चेत् शोचरैरुग्रेष्वदशोदसहस्रसहस्रचण्डिका क्रुद्धा शूलेन जगान्तं स तथापि हतो भूममूर्छितो निपातः ततुशुम्भं सम्प्राप्य चेतनामादकारमुखजगाञ्जरैर्दैवी कालीं विसृणं दा पुनश्चकृत्वा बाहुनमिदं धनुजेश्वरचक्रधेन छादयामचण्डिकां ततो भगवती विगुद्धा दुर्गति दुर्गार्तिनाशने विजयितानि चक्रणे सहस्रेशायकांशतान् ततो निशुम्भ वेगेन गदामादाय चण्डिकां पितावत् वै हन्तुं दद्यसेन समावृतः तस्य पतिदेवाशु गतं चेत् चण्डिका खड्गेन चूर्धारणशोचशूलं समाधिशूलतं समायातं शुम्भमरार्दनं देव्यादशूलेन वेग विधेन चण्डिका भिन्नशूलेन विधानि सुतोपरा महाबलो महावीरतिष्ठति पुरुषो वदन् ततो निशामतो देवी प्रास्य स्वनमतत्तदाश्रचिजेन खड्गेन ततो सा वदद्भवितत्सिंहाचकादोग्रं तथा शुनशिरोधनादुकुशान्ताकाली कौमारी शक्तिनिर्भिन्ना केचन्येश्वरमहासुराः ब्रह्मणिमन्त्रभूतेन हिरण्यनिराकृताः माहेश्वरशूले भिन्ना वे तथा पर्यावारिदुण्डखादे भुवि खण्डं खण्डं चक्रेण वैष्णवे दानवाकृता वज्रणचन्द्रहस्ताग्निमुक्तिं केचित् विनेश्वरसुराः केचन महापदविचिता चापरकाय शिवदूतविनकाधिपै ॐ स्वस्ति मार्कण्डपुणसावणिकमन्दिमात्मे शुशुम्भमोचो नाम नमो स्वस्ति दुर्गार्पणमस्तु। ॐ उत्तप्त हेमरुचिरां रविचन्दवहनीनेत्रां धनुष्शरयुताङ्कुशपाशशूलं दम्भैर्विजयं शिवशक्तिरूपां कामेश्वरीं प्रतिभजामि धेन्दुलेखं ऋषिरुवाच निशुम्भं नीतं दृष्ट्वा भ्रातरं प्राणसमितमनिमानबलं जीवशुम्भ क्रुद्धवृद्धच बलावलीपादुष्टे त्वां मा दुर्गे कर्मावन्यसमलमाचिद्वितस्यातिमरणे दैव्यवाचैकैवाहं गततृतीयागमापरापशीदा अवसुष्टमय्येव शन्त्यो मधिभूतसमस्ता देव्यो ब्रह्माणि ब्रह्मकाल्यं तस्यातिवास्तनो जग्मोरीक्यं सिद्धाम्बिका देवी वाचामि ऋषिरुवाच युद्धं दिव्या शुम्भजोपयोः पशनां सर्वदेवानां दृढं च धरुणं सर्वदैशस्त्रे दारुणैर्वतमधूर्या सर्वलोकभयङ्करं दिव्यास्त्राणि चतुर्षो मोचयन्ताम्बिकातमञ्जतानि दैत्येन्द्रप्रतिघातघटतरिभिः मुक्तानि तेन चतुर्णानि दिव्यानि परमेश्वरपञ्चरीरेवग्रहुङ्कर्णोचरणदिविदशते देवी माचार्य सुसुरा स्वपि तदुपिता देवी चिन्हधनुषेन्द्रचिचेत् देवी जगन्नाथामेव सकले तथा भानुमदादेवीं दैत्यदेवमतिभिः ये चेत् चण्डिका धर्मदेव देवान् चर्मचारकमलमदासुरदादैत्यचन्दर्मसारथैः चक्रापद्ग्रहं घोरमम्बिका निरुद्धाचिदाचरैः देवीं गगनमाजतरब्जनिराधायुधेचण्डिकन्नुते तदा चण्डिका च परब्रह्मचकृतपदमं ततो नियुद्धं सुचिरं कृत्वा तेनाम्बिकासौतपाच्य भ्रामयामास चिक्षेपधरणीदले स चिप्तोधरणीं प्राप्य मुष्टिमदं विवेकितः वेदावदुष्टात्मा चण्डिका नृत्यतमायातं देवी सर्वतीर्थजनेश्वरं जगत्याम्बाति यामस विद्वा शूलेन वक्षसि सकदास पादोर्भं देवी शूलाग्रपिचितचालनं सकलां प्रतिम। देवां सुपर्वतां तथा प्रसन्नमखिलमते तस्मिन् दुरात्मनि जगद्वासमति पापनिर्बलं च भवन्मोतपादमेघासुलकाय प्रसंसे शोम ययुजरितो भार्गवाहिन्या सदासंसदपतिते दुरितौ देवगणा सर्वहर्षनिर्मानसा बभूवुर्निते तस्मै गन्धर्वलतं जगुः अवदनतैवानतौ चाप्सरोगणाः बभूवुपण्यदासबाधा प्रभुः दिवाकराजाजुलजाग्ने शान्ता शान्ता दिग्जनिता स्वनाः। ओम स्वस्ति मार्गणे पुनः मन्त्र देव मातु शुभ मोक्षो नाम दशमोत्सव श्री दुर्गार्पणमस्तु। ध्यानम पालर विद्युत मिंदु किरीटां दुंगा गोजां नयनत्रय युक्तां स्मेरामोगिं वारदांगुज पाशा भीतिकरां प्रभजे भुवनेशं ऋषिर्वच देवते तत्रमासुरेन्द्र सिन्धसुर भनिपुरोगमासां गातायने दुष्पुरुषलाभाद् विकाश वज्राजुकाशिदाजा देवी प्रपन्नार्थे हरे प्रसीद प्रसीद माधर जगतो किल च प्रसीद विश्वेश्वरि पाय स्वामेश्वरी देवी चरा चरज आधारभूता जगतस्त्वमेक मयि स्वरूपेण यदस्थितासि अपं स्वरूपा अप्यायते कृष्णमलङ्घ्य वीर्य त्वं वैष्णवी शक्तिरनन्तवीर्या विश्वस्य बीजं परमासि माया सम्मोहितं देवी समस्तमेत त्वं वै प्रसन्ना भुवि मुक्तिहेतु विद्या समस्ता तव देवी भेद श्रिय समस्ता सकल जगत्सु त्वयैकया पूरितमम्बयैत आदेशो देशव्यापारपरो सर्वदा देवी सर्गमुक्तिप्रदायिनि त्वं सदा तृतीयका भवन्तु परमोऽङ्गय सर्वस्य बुद्धिरूपेण जनसति संस्थिते स्वर्गावर्गदे देवी नारायण नमोस्तुते काष्ठादिरूपेण परिणामप्रदायिने विश्वस्य वरदौ शक्ति नारायण नमोस्तुते सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधके शरण्ये त्र्यम्बके गौरी धनसागरालपदने शिरोमालय भूषणे चरण मुण्डे नारायण नमोस्तुते लक्ष्मी लज्जमामिते षट्रे पुष्टे सुते ध्रुवे महारात्रि महाविदे नारायण नमोस्तुते मेदे सरस्वती वर्य भूति भावृतामसि नेते त्वं प्रसीद नारायण नमोस्तुते सर्वस्वरूपे सर्वेश सर्वक्ते समन्विते भयवज्रायिनो देवी दुर्गे देवी नमोस्तुते मयिते पदनं सौम्य लोचनत्रे भूषणं भादनं सर्वविधि विगतने नमोस्तुते जलाकरालमध्य उग्रमशेष सुरसुरं त्रिशूलं वेदर्वदकारि नमोस्तुते नस्ते स्वर्ण देवी दमवे नुसुदानि वा आसुराश्री कुवदा पुंगचार्चितस्य कृतौ जल शुभाय खड्ग भवतो चण्डिके धाम दुष्टारुष्टादो कामान सकलान विष्णामासीदानां न विपन्नरणं त्वामासीदाया शेतां प्रयन्ति एतद्कृतं यद् कथनं त्वयद् धर्मद्वेषां देवी महासुराणां रूपैरनेकैर्बहुधात्ममूर्ति विद्वां विकीर्तनं प्रकरोति कन्या विद्यासु शास्त्रेषु विवेकदीपे स्वादेषु वाक्येषु जगद्वदन्या मम त्वकर्तेति महन्धकारे विभ्रमयते तदेव विश्वं रचन्ति यत्रोग्रविषजनाग तत्र रयोधसु बलानि यत्र यत्र ददाब्धि मध्ये तत्र सिद्धातं परिपासे विश्व विश्वेश्वरी तां परिपासे विश्व विश्वात्मिका धारयसि देवेश विश्वेश वन्द्या भवति भवन्ते विश्वासयाये त्वयि भक्ति नम्रा देवी प्रसीद परिपालय नो नित्यं यदा सुरपदा तदु नैव सन्ध्या पापानि सर्वजगतां प्रशमं नयाशु पद्पादभागजनितां जमोपसर्गाम् अहं प्रसीदत्वं देवी विश्वादिहरणितलोकवासिनां हे लोकानमृता देवी वाचा तदमृणुतं रेचां जगदमुपकारकं देव उचु सर्ववादा प्रशमनं त्रैलोक्यस्य क्लेशमेव त्वया कार्यमस्मद्वैर्विनाशनं देवी वाचा भवेस्वतेन्द्रे प्राप्ते अष्टामशमयोगे शुम्भो निशुम्भ चैव न उत्पत्स्यते महासुरौ नन्दगोपगृहे जाता यशोदा कर्मसम्भवा ततस्तो नाशयिष्यामिन्द्याचलनिवासिने पुनरपितरोद्रणरूपेण प्रतिवीतले अवतरणिष्यामि वृचितां सुधानवान् रघुवज्ञान्ता च दानुग्रविचितान् महासुरान् दानमुखसोपहादस्तो मां देवतासुरकिमर्दलोकितमानवाः विस्मन्तो व्यारिषन्ति युतं यद्गन्धिकां भूयश्चित्त वार्षिक्या विषमनामसे मुनिविसन्ता भूमसमविषाम योनिजात दशते नेत्राणं निशामि कीर्तिषन्ति मनुजा शताक्षिमिति मां ददातु त्वमखिलं लोकमात्मदेव समुद्विवृषामि सुरा शाकरवृषे प्राणधारके जगमृति विख्यातता दास्याम्यहं भवितदेव सुरकमाख्यं महासुरं दुर्गा देवी विख्यातं धर्मे नाम भविते मनसामिता भीमं रूपं कृत्वा हिमाचले रक्षांसि भक्षयिष्यामि। कथं तन्मे नाम भविष्यति दारुणगत्रैलोक्ये पामदं कश्चित् तदं राम रूपं कृत्वा सङ्गे षट्पदं त्रैलोक्यसिद्धार्थपदिष्यामि महासुरम्। ब्राह्मणति मां लोकाः शोषन्ति सर्वदा तं यदा यदा पादपादानमता भजते तदा तदा तीर्यं करिष्यामि हरिशङ्क्षयम्। ओं स्वस्ति मार्गणपटसावणिकमन्त्रे देवी मातृ देव्या सुधीर्णय मेघादुषो सर्वं श्री दुर्गार्पणमस्तु। नीलाष्मनुदिमासपादशकां सेवे महाकालिकां यामास्तत्सपते हरौ कमलजो हन्तुं मधुं कैटवम्। ओम नमः शन्निकाय ओम मार्कण्डे वाच सावर्णे सूर्यतनयो यौवनगुतिसमिति श्रामितुपतिमिस्त्रान् मम अस्मानुभावेन महाभागसामृतनयो रविज्वारुषेन्द्रे पूर्वं चेतवर्षपद्वसृतो नाम राजपद्मसजितमण्डल। पालितं पूर्वमया हिनं परं मम एवं यातकान् मुखान् समग्रशीलस्य कुर्वत् विस्ततं व्ययम् सजितसुतुकेन स्वयं कोशकमशेतजानच सततं चन्यामसपादिवततपेवाशमावसितेवशमगतसा कस्तं भूयतु चागमनतर्कः कस्य सुखविकस्मात्तं दुर्मनाय विलक्षिते इत्यागणं च तस्य भूपति प्रणयोदितं प्रत्युवाच तं वैश्य प्रशय वनदो निमं वैश्य वाच समाधिर्नाम वैश्य वन्दपन्न धन्नां कुले दुरते दारै नस्तस्य धनुर्वत् सद्भिः दीन च धने दारै पुत्रः मेदं वनमागतो दुःखि नस्तवदबन्धुवे वेदिपुत्राणां विशेषकुलात्मिकं नाम च धनं च संस्थिता किं नु तेषां गृहे किं किं नु सामर्थ्यं ते कथं ते किं नु सविता दुरिता किं नु मे सुधाः राजोवाच विनिरसो बालवदेशु किं करोमि वदाति मम निषुडामनसि न यत् प्रेम प्रणवं चितं कुर्वन् तेषां कृते निःश्वासो जायते गौरमी राजोवाच भगवन् काहि सा देवी महामाये यां भवान् ब्रवीति सा कर्म किं निजगित् प्रवाचा देवी च सुरपादितुपात श्रुतुमिच्छामि तत्तो ब्रह्मविदां वर। ऋषिरुवाच नित्यैव सा जगन्मूर्तिता सर्वमिदं तदमितापि सत्मत्पतिर्बहुधा श्वेतमो देवानं कर्षितमाभिर्भवति सा यदा लोके सान्निध्यं विधीयते योगिनां यदा विष्णु जगति कारणविकृते अस्ति संजितकल्पान्ते भगवान् प्रभु तदा तव सर्व घोर विद्याघातो मधु कैटव विष्णु कर्ण मोरोद्भूतो गन्धं ब्रह्माण्ड भूतो सा नमैकं विष्णु स्तो ब्रह्मा प्रजापति श्रोताव सुरौ जोग्रप्रसन्नो जनार्दन सुराव योगिनां धामिकर्ते भूतनार्द हरिहरणकृते विश्वजं जगतां कारणमिश्रणामगति विष्णु दलं देश प्रभु ब्रह्म वाच तं स्वाहा तं सुधा तं हिविष्टकर सुरात्मक सुधा तं श्री निद्रा मातरात्मक अधमद्राजा नित्य अनुज विशेष तं संन्यासावत तं देवी जनि प्रातोहित धर्मति विष्णु त्वयित जगल त्वयित बल देवी तं सर्वदा विष्णु श्री तं श्री उपाज बल सिंह दुर्पाद महाविद्या महामाया महामेधा स्मृति महामोहाज भवति महादेव महासुरे प्रकृति सर्वस्य गुणत्रय विभाविनी कालरात्रि महारात्रि मोहराज दारुणतम श्रीस्तोमीश्वरितम हृदय शांति शांति रेव च खड्ग शून्य गोराग धनि जगन्नाथ शंकरि जापि जापिनि वान पुष्ण प्रकादा सोम सोमधरा शिव मय सुंदरी पर प्रण परमात्मा महेश्वरी या किंचित क्वचित वस्तु सद सद वाकिलम सर्व शक्ति सातम दाया जगत जगतपति योजक सो पितरावशम निता कस्तोतमेश्वर विष्णु शरणम मीशान हे भज गर्द कस्तो शक्तिमान भय जातमे तम प्रभावेश्वर विसंदा मो यदुदादशा वज्रम दोकहि रवनपदम जगत स्वामी नितम चितो लघु भूत चक्रिताम सतमे तम ऋषिरुवाच एवं सुदाता देवी रामस्य ब्रह्मणो व्यक्त जन्मनः उत्तस्तौ जगन्नाथ उत जगन्नाथ मुदुजनार्दन वीर्यपराक्रमौ क्रोधरतेगणामतं ब्रह्माणं जीविते भगवान् पञ्चवर्षसहस्राणि वरोप्रणभ्यो तावति बलन्मतो मायमोहितो युक्तबन्धो वरस्मतो वेदापन्ति विकेश्वर ऋषि भगवान् वाचि भक्तिवेदान्ते सोममध्याभावि किमन प्रणते जपति मधुकैटमोक्षो ध्याओम गां शक्तिमसिं चरुचलं घण्टां सुरावाजनं तुलं पादशनिदतिमस्य प्रसन्नानं सेवे शैरीमर्दिनी महालक्ष्मीं सरोजसिदां ॐ ह्रीं श्रीरुवाच देवासुरमोति युद्धं पूर्णं मोदशतं पुरा महिषेश्वरणमतिपेदेवांश पुरन्दरते महावीरदेवसेनराजितं जिद्वाचक्रान्तेवानेन्द्रपरमेशासुरा तथा प्रजता देवा पद्मिनी प्रजापतिदुरस्कृतराजदेशगौडदशोत्थाप्रथमदेवस्यासुरमेशासुचितं सुरीन्दाग्निन्दुलं योसवर्णस्य चातिकलसोऽसमीयवातिश्रदेवगणयाकता सर्वे then देवगणवेशरन्दितामर्त्या महिषासुरात्मना देवतवगतं सोमवनार्विशेषं सर्वनवरुणास्मोततविचिन्तमितं निशम्यते वनं शान्ति मधुसूदनचकारस्कोपं शुम्भुश्च भ्रुगुडिगुडानं ततोति गोपुण्यस्य निर्गतं सुमन्ते समगच्छादाकूटं चलन्तमी पर्वतं ज्वालाभवति अतुलं तदर्थ तेजासवदेवशरीरसमतभुन्नानि व्याप्तलोकान् दृशातिजामं तेजस्तानचानुकं जान्मे च भवन् केशा पापोष्णतेजा सौम्यन संयोर्गमन्दं जन जावावता वरुण चंगोरुन्दम तेजा भव वरुण तेजा पादोत्तम तेजा वसुनं च वरुण गोपृचनासिका वसंसुदन्ना भूतं भूता प्रजापति तेजा नैन धृतं जगे तदा पावक तेजा भूषण तेज समनलस समन्देशं जय देवनं समो तेजां शिवं सत्समदेवान तेजं समद्वा तामिलकमदं प्रापुरमरमशार्दा सकलं शूलादिनिष्कृत तदोत्सिपिनागते शुक्रं तद्वान् शोषण समद्वाति सुवर्चकृतः शङ्खं जावृण शक्तिं ददौ तैः उदासनाग्रं मारुतवान् चापगुणं समद्वाद कुलिशादमरादिव तदो तस्य सहस्राजो घण्टामैरावत करलदण्डादमो दण्डपाशुं चाम्बोदरतो प्रजापति चामाक्षमालां कमण्डलं कटं चरणं चरणमालां शिरोदाचामलं हारमञ्जरे ददाताम्बरे चूडामणिदादिव्यं कुण्डले कटकानि च चन्द्रदाशुमनं केयूरं सर्वासु नूपुरं विनोदत्व क्रैव्य गमनो उत्तमं सङ्गुलीकृतां समस्त सङ्गुलीषु विश्वकर्म तत्त्वस्य परशुं जातो निर्मलम् आसराणिकरूपाणि दावेदं च तज्जलानं जालं सुरजापरम अता जलजस्य पंकजं जातिशोभनं मानसिकं वरदान च तदाशून्यं सूर्य पान पादनाद ते प्रतिमां तस्यानन्तरं गुरुणमावृतं नमोदमाय तदादिमाता प्रतिशब्द भूत सुजपसकला लोका समुदशिखं विरय चेलु शकला च जयति देवा च तथा तामूचु जयति देवा च मुदा तामूचु वाहिनीं दोषरूपणे जन भक्ति नमनाथ मोद विश्वास समस्तं जयलोकमनार समुद आह किमिति किमुदातवश महिषासुरभितावतां शब्दमजविदातदेवबलकदुरयं दुषः पादाक्रान्तवतुभं क्रीडुलकिताम्बरं शोभिताशुपादां धनुजाजने सुरेन्दां तेजोपसहस्रणसमन्ताद्वावसंसिनां तथा प्रवृतयुद्धं दया देव्या दुरद्विषां रसराजप्रबुधार्मोक्तैरादेविद्गन्धनं महिषासुरसेनानि चक्षुराग्यमासुरः मर्युधे चामरजैने चतुरङ्गुलजलान्वितः रतनाम रथानामयुतै षड्भिरुद्राग्र्य महासुरायुधायुधानं सहस्रेण महानुपञ्चाशुरायुधानं शतैः पशुरासुधेर्णगजवाजे सहस्रौकिरणैकैः परिभारितः वेदो गता नमकोट्या च युधे स्मृतिता विडालाकयुधानां च पञ्चाशुरायुधे युधे संज्ञे तत्र दानं परिभारितः निशतत्रायुधशोधनागरवृता युधे संज्ञे व्यसतमासुरः कोटिकोटिसहस्रैषोरन्तानां तदिनां दायानं च युधे तत्र शत्रुमनिभिन्दिबालासिपीश शक्तिरुन्द्रिता युधे संज्ञे देव्या खड्गे परशपटिसे शक्ति शक्ति केसरी दशरासुरसेनेषु वनेष्वेव हुताशनः निःश्वासान् मुमुचे यां च युध्यमानारणीम्बिका तैव सन्ध्यः सम्भूता गणाशतसहस्रशा युधोऽसुभिर्भिन्दिपालस्य परिचयनाशयन्तो सुरगणान् देवशक्ति वृन्दावाद्यन्त पठान् गणाशङ्कदापरमृदङ्गांश्च दैवान्य तस्मिन् युद्धमहोत्सवे ततो देवीशूलनगया शक्तिवृष्टिभिः खड्गादिभिश्च शतशोनिगानमासुरान् पादयामास जैवनन् घण्टास्वन् विमोहितान् असुरान् भुवि हृताः केचन भूमिभिन्नाशूलेन वक्षसि निन्दराः घर्षरोगेन कृता किचरणाजिरेशेन अनुकरणा प्राणमोचुसुरसाधना केचन पावचिन्न चिन्नाग्निवासदापरे शिरांसि पितृन्येषा मन्यमदवेदा विचन जङ्गास्तपरे पितुर्म्यां महासुराग्नि पाक्षचरणा केचिदिव्या तदा कृताः छिन्निबीजान्यसरसिनिपिता पुनरुत्थिताः। महिषासुरसैन्यमोचो नाम द्वितीयो सहस्रे ध्यानम्। ओम उद्यद्भानुशास्त्रकान्तमरणक्षौमां शिरोमालिकां रक्तालिप्तपयोधरां च पटिं विद्यामभीतिं वरां हस्ताब्जदिं गणत्रेन्द्रविलसदस्तवक्त्रारविन्दाश्रियं देवि वन्दे मांसुरत्नमुकुटां वन्दे रविन्दस्थिताम्। ॐ ऋषिरुवाच न्यन्यमानं तज्जन्मवलोक्य महासुरासेनाशिसुरगोपादेवतामेकं स देवीं सर्वर्षेण वर्षसमरे सुरा तदा मेरुगिरे सिंहं तोयवर्षेण तोयदा तस्य जित्वा ततो देवी लीलिवज्रोद्ग्रान्तजगान पाणिरन्तारं चैवाजनमचेदश धनुसद्योदजं जातु समुचितां वेव्याद चैव गातेषु धीर्नधर्मशानुगहि सचिनधर्मर्दवदाशो पितावधां देवी खड्गजन्मरोसुराः सिंहमाहद्य मोदने जगामुजे सभ्यधीमति वेगवान् तस्या खड्गभुजं प्रापिपालनिपदन्ता तच्चकराशूलं सुगोपादनं लोचना चैव च ततस्तदुपत्रकलमहासुराः त्याज्वल्यमानं तेजोभिरविमरातेष्वतपतज्वलं देवमुञ्जत तज्ज्वलजा तेन नितं समासुराते ते तस्मिन् महावीरे महिषसमुपतो जगाम गजारूढ चामरतिसार्धना सोऽपि शक्तिमोचातदेवतां विकतुरं करव्यतामपादयामास निष्प्रभां भग्नां शक्तिं प्रदां दृष्ट्वा क्रोधसमन विदः जिजेवचामरशूलमायतपिसज्जना तथा सिंहसमद्वद गजकुम्भान्तरिस्तः भाविधन दिव्यते तेनो चेदृशहरिणा युध्यमानो ततस्तस्तौ तास्मानागान्मयीं गतयुधति सन्नमदौ प्रहाररिदारुणैः वेगेन काचिदपरान्नादनवरुणचन्निश्वासमनिनपादयामास भूतले निपातप्रमदानिकमपितावत्सोऽसुरासिंहबन्धु महादेवकुपुञ्चकृतोऽम्बिका सोऽपि कुमार महावीर सिंहमदं जगर्ष जगर्ष जगर्षतस्तु करं देवी खड्गेन निर्गततो महासुरो भूयो नामाशमर्वाजदा तदेव शोभयामाद्रलोकं सचराचरं तदा क्रुद्धा जगन् माता चण्डिकामान मध्वं पुनः पुनः चैव चासुरं लोचनानन्दचासुरासोऽपि बलभिर्मदत्तः विषाणाभ्यं च चण्डिकामृति भूतना सहस्रदां प्रहितांसेन चूर्णेदेव श्रुतकरैः उवाच तमदो दूतं मुखरागा कुलाचलं देवी उवाच गजगजनं मूढमति यावद् व्याम्य मया त्वयि मते त्रैव गजसिद्धसु देवता ऋषिरुवाच एवमुक्ता समुत्पाद्या सारूढा तामतासुरं पादेनाक्रम खण्डे च शूलेन दाढे ततो सोऽपि पदाक्रन्दस्यामुखतः आदनिष्कान्ते वासुदेव वीरेण समृद्धा दृष्कान्ते वासुदेवाने महासुरः तयामासना देवशिर जित्वा निपद्धा ततो आकृतां सर्वं देतसेनं नाशतपरशं च परं जगमुसकुला देवता कर्तुषुस्तां सरा देवी दस दिविर्महर्षिभिः जगुर्गन्धर्वदेवनतुशाब्जुगणा ॐ स्वस्ति श्रीमार्गं निपुणसावण्यके मन्वन्तरे आत्मैषा सुरमोचनां तृतीयो स्वस्ति ध्यानम्। ॐ ऋषिर्वाच शङ्करादयासुरगणानि देहि वीर्य तस्मिन् दुरात्मनि सुरारपरिच दिव्यातां दुष्टुप्रणतिनं रशिरोदरां सवाभि प्रहर्षफलकोद्गमचारुदेहा दिव्याय यातमिदं जगदात्मशक्त्या निशेषदेवगणशक्तिसमूहमूर्त्या तामम्बिकामखिलदेवमहर्षिपूजां भक्त्यानतास्मृतधातु शुभानिशान् यस्या प्रभामतुलं भगवानन्दो ब्रह्महरजनैः भक्तुमलं बलं च सा चण्डिका किल जगत्परिपालनाय नाशाय चाशुभभयसमतिं करोतु या श्री स्वयं सुकृतिनां भवनेष्वलक्ष्मी पापात्मनां कृतधियां हृदयेषु बुद्धि श्रद्धा सदां कुलजनप्रभवस्य लज्जातां तां। सदा स्म परिपालय देवि विश्वं किं वर्णयाम तव रूपमचिन्तमेतत् किं चादिवीरमसुरक्षय कार्यभूरि किं चाहवेषु चरितानि तवाद्भुतानि सर्वेषु देवसुरदेवगणादिकेषु हेतु समति जगदां त्रिगुणां विदोषेण ज्ञास्य हरादिभिरभ्यपारा सर्वाश्रयाखिलमिदं जगदंशभूता मव्याकृता हि परमा प्रकृतिः यस्या समस्तसुरता समुदीर्णेन तृप्तिं प्रयाति सकलेषु मघेषु देवी स्वाहा शिवै पितृगणस्य च तृप्तिहेतुरुच्चारिषते तमत एव जनैः स्वधा च यो मुक्तिहेतुर्वचिन्त्य महामृता त्वामभ्यसते सुनितेन्द्रतत्त्वसारैः नमोक्जातिभिर्मुनिभिरस्त समस्तदोषैर्विद्या सा भगवती परमा हि देवी शब्दात्मिका सुमिलनकिजुषान्निधान मुद्गीतरम्यपदपाठवदां जसाम्नां देवी त्रयी भगवती भवभावनाय वातज सर्वजगदां परमार्तिहन्त्री मेधासि देवी दुर्गा दुर्गभवसागरनौरसङ्गा श्रीकैटभारहृदये कृताधिवासा गौरी त्वमेव शशिमौलकृतप्रतिष्ठा ईशा सहस्रममलं परिपूर्णचन्द्रबिम्बानुकारिकनकोत्तमकान्तिकान्तम् अत्यद्भुतं वृद्धमातृषा तथापि वक्त्रं विलोक्य वससा महिषासुरेण दृष्ट्वा तु देवी प्राणान्ममोजमैषस्तदेव चित्रं कैर्जीव्यते। प्रयादो मद्वेदि नूनमहितान् विरिहंसि देवी दृष्ट्वैव किं न भवति प्रकरोति भस्म सर्वासुरानरिषु प्रतिप्रहिणोषि शस्त्रं लोकान् प्रयान्तरिपोऽभिशस्त्रभूता इत्थं मतिर्भवति तेषु पितेति साध्वी खड्गप्रभानिकरविस्फुरणैतदोग्रेषु लाग्रकान्तिनिभेन्ति सुसुराणां यन्नागदा विलयमंशुमदिन्दुखण्ड योगार्णं तविलोकदां तदेतद् दुर्वृत्तवृत्तशमनं तव देवशीलं रूपं तदैतव चिन्त्य मधुल्यमन्ये वीर्यं जहन्द्रितदेव पराक्रमाणा वैरेष्वपि प्रकृतैव दया त्वयोत्थं केनोपमा भवतु ते स पराक्रमस्य रूपं च शत्रुभयकार्यतिहारिकुत्र चित्ते कृपा समननिष्ठुरता च दृष्टा त्वय्येव देवरते भुवनत्रये मे त्रैलोक्यमेतदखिलं रिपुनाशनेन द्रातं वय त्वया समरमूर्धनितेऽपि हत्वा नीतादेवं रिपुगणा वयमभ्यभासमस्माकमन् मतसुरारिभवं नमस्ते शूलेन पाहि नो देवी पाहि खड्गेन जयम्बिके घण्टासुरेण पाहि चापजानि सुनेन च प्राचां रक्ष प्रतीच्यां च चण्डिके रक्ष दक्षिणे ब्राह्मणत्मशूलशूद्रासंतश्री सौम्यानि यानि रूपाणि त्रैलोक्ये विचरन्ते यानि चातत् घोराणि तैर्यास्मास्ता भुवं खड्गशूलगदादीनि यानि शास्त्रतेऽम्बिके करवल्लभसङ्गीनि तैरस्मान् रक्ष सर्वदा। ऋषिरुवाच दिव्यैः नन्दनो वै अजिता चितां धात्रिता गन्धानुलेपनैः भक्ता समस्ते दिव्ये धूपे धूपिता परापसाद सुमुखी प्रसमस्तां प्रणतां सुरान् दिव्योवाच प्रीतां दृशा सर्वे तस्मत्त्वपाञ्चितं सर्वे देव औजोः भगवत्याकृतं सर्वं किञ्चितं शिष्यते यदं नेता चतुरस्माकं महिषासुरा इति चापि वरोधेय स्वयास्माकमैश्वरे संस्मृता संस्मृता तं नो चेता परमामदः यश्चमृतस्य वैरेभिस्त्वं शोषितमलारणे तस्य विद्या देवैर्धनदारत् सम्पदां हृदयस्मत् प्रसन्नातं भवेदा सर्वदाम्बिके। ऋषिरुवाच इति प्रजादिता देवे जगतोर्तिजितात्मना तथेत्युक्ता पत्रकारिवान्तरिदानिव इत्येतकथं भूपसम्भूता सदा पुरा देवी शरीरे जगद्हृदयस्नि पुनश्चगौरिदेहाभवद्भूता सुमृशमयो शक्षराचलोकं देवानुपकरणे तजुणसमया घातमदापदे ह्रीं ॐ स्वस्ति मार्कण्डपुरस्य पुराणे सावणिकमन्मन्त्रदेवी महात्म्य सकलनामन्तोर्धोत्सव श्रीदुर्गार्पणमस्तु श्री उदरचरित्रस्य सर्वदृशेवतानुषु चन्दा शक्तिर्ब्राह्मणबीजं सूर्यदत्तं सामवेदस्वरूपं उदरचरित्रपाठे विनियोगः। ध्यानं घण्टाशूलहलानिशङ्खमुस्कले चक्रे धनसायकं हस्ताब्जे ददतं सच्चिदांशुप्रभां गौरी देह समुद्भवां त्रिगदामाधारभूता महा पूर्वामत्र सरस्वतीमनुपजे शुम्भादिदैत्यार्दिनीं ॐ क्लीं ऋषिरुवाच पुरा शुम्भनिशुम्भाव्यासुराभ्यं श्रीपदे त्रैलोक्यमेकभागाचेतात् तावेव तत्त्वधिकारं दैन्दं कबीरमதிयामं चक्रादे वरुणस्य च तावेव नोटिं च चक्रधर्मणिकं च तदेव प्रणतोता भ्रष्टाच पराजिता माताधिकारसरसा ताभ्यां सर्विनाकृताः महासुराभ्यां तां देवीं स्मृति पराजितां दयास्माकमरोदयतो स्मृता किलात् भवदामना शेषामि दर्जनात् परमापदाति कृत्वा अमदिं देवाहिं वन्दं नगेश्वरं जगमचतुर्थो देवी निषुण्णमापदुष्टवो देवावजुः नमो देवे महादेवे शिवाय सर्वमानवकृते भद्राय प्रणतास्मदा रुद्राय नमो नित्याय गौरी धात्रे नमो नमः ज्योत्स्नाय जन्तुरूपिणे सुखाय नमो नमः कल्याणप्रदां हृदय सिद्धे कुर्मो नमो नमो नैर्देव भवदां लक्ष्मी शर्वाणि नमो नमः दुर्गा दरबारे सारस्वकारणे गातदेव कृष्णाय तमो नमः अतिसौम्य तिरोद्राय दातसे नमो नमः नमो जगद्वृद्धिशाय देवकृते नमो नमः ध्यादेव सर्वभूतेषु विष्णुमायति शब्दा नमस्तसे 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 नमो नमः या देवी सर्वभूतेषु चैतन्यविधीयते नमस्तसे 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 नमो नमः या देवी सर्वभूतेषु बुद्धिरूपिणी नमस्तसे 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 नमो नमः या देवी सर्वभूतेषु निद्रारूपिणी संस्था नमस्तसे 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 नमो नमः या देवी सर्वभूतेषु क्षुधारूपिणी संस्था नमस्तसे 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 नमो नमः या देवी नमस्तस्यै नमस्तस्यै नमो नमः या देवी सर्वभूतेषु शक्तिरूपेण संस्था नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु तृष्णारूपेण संस्था नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु शान्तिरूपेण या देवी सर्वभूतेषु शान्तिरूपेण संस्था नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु जातिरूपेण संस्था नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु लज्जारूपेण संस्था नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु शान्तिरूपेण संस्था नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु श्रद्धारूपेण संस्था नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु कान्तिरूपेण संस्था नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु लक्ष्मीरूपेण संस्था नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु वृद्धिरूपेण संस्था नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु स्मृतिरूपेण संस्था नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु दयारूपेण संस्था नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु तुष्टिरूपेण संस्था नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु मातृरूपिणी संस्था नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु भ्रान्तिरूपिणी संस्था नमस्तस्यै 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 नमो नमः इन्द्रियाणामधिष्ठात्रे भूतानां जाग्रेषु या भूतेषु ततं तस्यै व्याप्तिदेवी नमो नमः चिद्रूपिणी या कृष्णाद्वेदव्यापिता जगत् नमस्तस्यै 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 नमो नमस्तुदासुरै पूर्वविशेषातदासुरेन्द्रदिनेश्वरी शुभानि भद्राणि बन्धुजावदा यासां पदं ज्योतिर्ददापेदैरस्माभिरिशाचुरै नमस्ते या च स्मृता जनमी वन्दिना सर्वभूत भक्तिविनमनभूर्तिभिर्शिर्वाचमितपते युक्तानां देवानन्दपार्वती स्नातमभ्यायोतो ये जानव्यानवृन्दनसवृतां सुरां सपुरोवद्वीसुते त्रिकाश्वीर्कुशतस्यास्य सुमद्भूता प्रविज्जीवा सौद्रमयि तद्क्रियते सुमदिते निराकृते सैद्धि वै समेत समरे निशुम्भिन पराजिते शशिर्गुदा तस्या पर्वतहरिताम्बिका कौशिकीति समस्तेषु लोकेषु गीयते तस्यां नरकदायां तु कृष्णावंसाय पार्वती कालिकीति मज्ञाते मातृकदा तदोम्बिकां परमरूपं विभ्राणां सुमनोहरं दतचण्डं मुण्डच वृतशुम्भयोः गाताभ्यां शुम्भाय जाज्ञाता देवसमनोहरा काव्यासि श्रीमहाराज भासदेवाश्रम देवताद्रिकदोषिरूपं दृश्यं केचित्तमं जयतं काव्यसौ देवी क्रीतां चासुरेश्वर श्रीरत्नमदे श्रीरत्नमदे चारवाङ्गे देवतेन्द्र भवान् दशमदि पणियोगजाश्वतिनि वै प्रो तैलोकतमस्थाने सामर्थ्यवान् ते गृहे रावतवजवानि तव रत्नपुरन्द्रा चाप्तिर्मालामुलानपङ्कजं छत्रदेवरुणं के कञ्चनाद्रवतिष्ठतायं चन्दनवरो यपुरासि प्रजापते प्रीतुर्गान्ता नाम शक्तिरिषितया हृता पाश। दुस्तव परिग्रहे यानि जान्यानि देवेषु गन्धेरि विशुर्गेषु भूतानि भूतानि दानि मय्येव शोभने रत्नभूतां तां देवी लोके मन्यामहे वयं सा तमस्मानुभागजतो रत्नभुजो वयं मानुजं वावे निशुम्भमुरुपक्रमजलाभागिरतमुदासवेद परमेश्वरि मधुरं प्राप्स्यते मत्वरिग्रहादेत बुद्ध्यासमालोच मत्वरिकृतां विचारशीरुवाच इत्युक्ता सा देवी गम्यनस्मिता दुर्गा भगवती भद्रादेदं धारितजगदेव्युवाच यस्यतिमुदं त्वया नात्र मैदाने चिद्वेदं लोकाधिपति शुम्भन शुम्भञ्चादितादृशा किं तत्र प्रतिज्ञातं मैदान क्रियते कथं श्वेतामलबुद्धि लघुदूतुवाच बलिदासि मयि भूतं देवी उरुहिमागता सहस्रं ययो ते सदृष्टातं देवी संस्था जगादोजे प्रिया यदि मलं शुम्भयोद्याद्य भवति मद्भदानं पश्यति जतो बलानयामेष गजगनवे देवी वाच वैतो बलवान् बलसमर्थबलयासि महाविवदत किं कुर्मः श्रीवाच श्रीवत्सोभ्यतामदपसरदपुलोचना ओंकारणदेवैव ओंकारणैव तं भस्मसकर्मगतकृतं ततो स्वैरं सिंहदेव ओम स्वस्ति मार्गण देवी महात्म्य शुंभ निशुंभ सेनानिधमलोचन मोक्षो नाम षष्ठोत्सव श्री दुर्गार्पणमस्तु। ध्यानं ध्यायेयमृतवेट सकलकपितं षण्मतं श्यामलाङ्गीं सस्तेकाङ्ग्रीं सरोजे शकलधरां वल्लकीमाति अन्तिम कलारपदमालं नियमित विलसच्चोलिकां रक्तवज्रमातङ्गीं शक्तिमाद्रां मधुर मधुमदां चिदर्गोदवासि बालं ऋषिरुवाचाग्यप्ततो यदा चण्डमुण्डपुरोगमाचो रङ्गमलो भेदायुरपितदायुधादिषुदेवीषदासं सिंहसुपरिचालितं सिंहे माति काञ्चनतिष्वदां तमातमतं चकृतः आकृजापजरा तदान्य तदमीवगाहतः गोपापरा चकारुचेरमिका केशेषु ग्रीवाया मदचापरं पादेनाक्रम्य जैवान्यमुर्सान्यमबोधयत्। दैर्वदानि सहस्राणि सहस्राणि धासुरायैः मुखिर्षादशनैर्मथितान्यपि चण्डमुण्डमोक्षनाम दुर्गार्पणमस्तु। ध्यानम् चेताश्रमप्रतापान्त्यकं सर्वसैन्यानां दैत्यामन्त्रेशः सर्वदैत्याचर्षितिरुदायुधागमनं चतुर्षितिनिर्यान्तो स्वबलिवृदा कोटिवीर्यस्मञ्चतुराणं कुलानि शतं कुलानि धौम्नानां निर्गच्छन्तु ममाङ्गया कालकातुर्धामौर्यकालके सदासुराः युधाय च निर्यान्त याज्ञाध्वरिधामाज्ञत्यागं सर्वति सम्बोधभैरवसाधनानि जगाम नमासेन सहस्रे भवृदा यान्तं चण्डिका दृष्ट्वा तस्य बीजनं जासुने पर्यामधरणी गगनान्दनं तथा सिंहमान देवी सर्वोषै परिवारिताः तस्मिन् भूविनाशदृशां भवाया परिसिंहनमति वीरबलान्विताः परमेश्वरो विष्णुनाम विष्णुवानं तद्वते शक्तिसरसुरान्तमायोमण्डलो ब्रह्मण शक्तिर्ब्रह्माणि समिध्यते माहेश्वर विचारूढादिशूलधरणे मायि बलिया प्राप्ता चंद्रिका भूषण मयूर परमानाद्यमाय दैत्यानमेघा गुरूपिणी। शिव स्वयं कमण्डलजलाक्षेपहते वीर्यान् मानि जागरो चतुर्णेन स्मधामते माहेश्वर त्रिशूलेन दा जगणे वैष्णवे तदा जगन गोमरे दा शक्ति गोपन ऐन्द्र पादरे सदसु दिद्यानम गुरुवर्षेण दण्डपरार्पितस्तनागरजतवशिष्टपुरामूर्तिपदमदं चक्रं च विदारिताः नकविदानां जानभक्त्यन्ति मातृं सिंहचारचरणतपतिं मगाचरणराजरसुराजबुधुतिपतिष्ठावेतुपृथिव्यापतिदां साजकादाजकदा इति मातृणं क्रुद्धं मातृं दिष्टाविपायैर्विविधैर्नेषु देवानि सैनिकाबलान् यदमायोगृतोर्दिविजं मातृदिबिन्दुरेधा भौमपदसहृतसमुद्पदे मेदिनपदप्राणसाधुरायुधेश करादा पणितजगता मातृतदेचन्द्र सोचरणवेदिविजमदाटितुल्यशामतससुपस्रावशोणितमतमतसुततो शोधातद्रुपस्तत्पराक्रमशामतपितासस्य वैष्णवी समरे जैन वज्रक्षणाम जगानः तदा दडाम जैन्द्रतम सुरेश्वरं वैष्णव चक्र भिन्न सुरासराव समस्या सरस्वती भावं तत् प्रमाणैर्महासुरैः मशत जगान कुमार जवार दासन मजृत शूलेन मृतक बीज मातृ विगतियादित सभावेन समात्रिकुम रक्त बीजो महासुरात जातस बहुधा शक्ति शूलता विरूपादियो वै रक्तौकस्तेनाशं सुरासुरासुरासेक सम्भूतेरसुरैः सकलं जगत् व्यपदामासीत् भय वाचाग्मनुतमं धामिषन्। देहातवसुस्रावशोणितं चामुण्डा संवृति जदे मुखे समदगदा ये सारतपात्रमासरा चामुण्डा भवति शोणितं देवी शूलेन वज्रेण बाणैरसे भरुष्टिभिः गणतबिजं चामुण्डाभिः शोणितं सपादमयि वृषसमादा नीरतज महीबलद्विज महासुरा ततस्ते हर्षमदुला महापुश्रीशानिपादमधुरं जातुर्नतसिंहदत्त ओम स्वस्ति श्रीमार्कण्डेय पुण्यसामण्यके मन्वन्तरे देवी महात्म्य बीजमोक्षनाम अष्टमोत्सवस्य श्री दुर्गार्पणमस्तु ध्यानम्। ऋषिर्वाचकारुकबन्दलमनदिविजनिपाते शुम्भासुरनिशुम्भजाते शोनिशुजावे हन्यमानं महासेन विलोक्यामर्षमुद्भवप्यतामन्यशुम्भोतमुख्यया सुरसेनया। चेत जन्म जापे रजन्द्रकं जन्मनिधे खड्गे च शक्तिं शिक्षे सुसुरं समावेश्य चक्रे श्रीकृष्णं कोपादमादृशं भूतशूलं जङ्गलाह दानवाव्यातं पुष्टिपातेन देवजप चापि चूर्ण्य आपिदातङ्गदां सोऽभिक्षिप्य चण्डिकामृते देवी देवी शूलेन भिन्नं सुतमागता देशसूरसन्तमयन्तमतभगवान् आहत देवी कपाणग्रपादित बुद्धलिज्मे भूमिशुम्भे भीमक्रम भारतदेव संकृतप्रियवन्दमामिकां स रथास्तास्तदा द्योजर्गृहीत परमविदय भुजैरष्टा विरलतुलैर्व्यापाशेषं भवौ नमः। तमायान्तं समालोक्य विदेवी जङ्गमाद्य चापि धनुजगादेवसम्पुर्यामगव निजघण्टा दृढजाता समस्ते सन्यां तेजोपति धायनाथ सिंहमानाथ इत्याजिते मामदे पुर्यामदिकरं गामदैव दिशो दिशा यदा कालसमन्तगणं शमामदाढ्यत कराभ्यन्तनिदान पाक्सुन तद्रोहिता राधासमशिमशुद्विजकारते शब्दरसुरते सुमगोपमयो दुरात्मस्ते वाजारामि गता। स्वस्ति श्री मार्कण्डेय पुनर्पणमस्तु ध्यानम्। दिव्यास्त्राणि सत्समुषेण धामिकावञ्जतानि देतेन्द्रतपतिघाजगरद्रेविमुक्तानि दैनिशास्त्राणि दिव्यानि परमेश्वर वञ्जदैर्यपगृहङ्गानुचरणतपशैर्देवीमाचार्यते सुसुरा सा पिता देवी देवी चकृणाम खड्गपादा शतचन्द्रभानुमतिपेदावदा देवी देवदेवदेवशुकटकं चिचितचन्निका धनुर्मतिशतिर्वाणि जन्मचारक्रमण राम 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 जगरामतिरं गौरममिगानन्दः नियोधम नियोधं कृत्वा तेनामिकसुत्पादभ्रामयामास जयजयधरणीदले सचिवतो धरणीं प्राप्मोष्टमुद्यम्य वेगतः वेदावदुष्टात्मचण्डिकादेवी सर्वदैत्यजनेश्वरं सुगतं पादयामास जित्वा चलनं कथासुभातरं देवी सुराग्रविजयशालिनीं शुक्लां पृथ्वीं सन्दीपां स पर्वतां तथा प्रसन्नमखिलमदे तस्मिन् दुरात्मं जगत् तथा देवगणा सर्वर्षनिभ्रमासभुवने तस्मिन् गन्धर्वरदा जगोपदान्तैवानन्दजापसरोगणः भो शान्ता शान्ता जीयन्तस्वना ओं स्वस्ति मार्गनिपुणसामणिकमुरन्त देवी महात्मे शुभमुखनाम दशमो श्रीदुर्गार्पणमस्तु। ध्यानं बालरविन्द्युतिमिन्दुकिरीटां तुङ्गकुजां नयनत्रययुक्तं स्मेरमुखे वरदाङ्कुशपाश भीतिकरां रभजे भुवनेशे नम ऋषिर्वाज देवादे तन्द्रमासुरेन्द्र सिन्धासुरापुराणिरोगमासं कात्यायनि सुवरिष्ठे लाभात् विकास भद्राज प्रकाशितेशाः न देवृन्नार्य हरे प्रसीद प्रसीद मातर्जगतो किलस्य प्रसीद विश्वेश्वरि पाहि विश्वं तमीश्वरि महेश्वरि विनतदास्यपां सौपसद्याद्वैकदादापायतदेशमलङ्गवीरतमिष्णविशक्तनन्दवीर्याविश्वबीजमर्मासिमाय समोहितं देवी समस्तमेततं विरसन्नभमुक्तिदासमस्तादेवी भेदाः श्रीसमस्तासकलजगत्सुस्थिरैकैवतमितखादिसुति सव्य परापरोक्ति सर्वदादा देवी सर्वमुक्ति प्रदायितं सदाशिवे काव्यबन्धु परमोदयः सर्वस्य बुद्धि जनसति संते स्वर्गावृत्ति देवी नारायण प्रदायिनि विश्वसुप्रदो शक्ति नारायण नमस्ते सर्वमंगल मंगले शिवे सर्वार्थजाति कृष्ण मगे कोटि नारायण नमस्ते सृष्टि स्थिति विनाशन सति विद सनातन गुणाचल गुणमय नारायण नमस्ते शरणागति नारद वैद्यनाथ प्राण सर्वस्य देवी नारायण नमस्ते हंस युक्त मानसे पूर्ण निरूपधारणे कौशाम्बा हरि देवी नारायण नमस्ते शूल चंद्राय धरे नमस्ते अंगचक्रदाशाङ्कृत परमावते प्रसिद्ध वैष्णवीरूपे नमस्ते करित कर्माचरित वराहरूपिणी शिवे नमस्ते नृसिंहरूपेण हन्तुं दैत्यान् लोकत्राण सहित नमोस्तुते वैरणे महावज्र सत्रणे नोजले वृत्रप्राण हरिचन्द्रे नारायण नमोस्तुते श्रीविष्णुति स्वरूपिणे सत्यदैत्य महाबले गुरुवे महारवे नारायण नमस्ते दशचक्रालवदने नारायण नमोस्तुते लक्ष्मी लज्जे महाविद्य सरस्वती पुरुषे सुध्रुवमानते महाविद्य नारायण नमस्ते महे सरस्वती वरे भूति भावृतम सर्वस्वरूपे सर्वेश नमस्ते ज्वारा कलालमत्युग्रम शेषासुरसुदनं भीतिर्भद्रकाली नमस्ते देवी अमृताभयं रोगानशेषान उत्पादपाकजनिताञ्च महोपसर्गान् वरदानप्रसीदतं देवी स्वातिहरणत्रैलोकमादिना मेले लोकानवरदाभ देव्युवाच वरदां सुरगणावरं मनसि चदायितं ऋणतं शतामुपकारकं देवाउचो सर्वादपरशुणं त्रैलोक्यासैकलेश्वरी एवमेव त्वया कार्यमस्मद्वैरविनाशं देव्युवाच भविष्यति महासुरौ नन्दो गृहे जातश्रोतागर संवादतस्तु नाशेषमिन्दाचलनिवासने पुनर्पितरोधनर्पेण पृथिवीतले रमतिरण्यशामिरुचितां सुदानवान् भक्षयन्ता च दानुरणविचितां महासुरं भविष्यान्ति कुटुम्बिजाटिमिकसोमवाततो मां देवता स्वर्गे प्रतलोके च मानवाः स्तुवन्तो व्यारिषन्ति सतमृतन्तिकां भूय च वार्षिकमनावृषामनामसे मुनिविसन्ता भूमौ समविषामि योनिजातशतनेन्द्रणं निर्मुणि कीर्तेषन्ति मुनिजा चदाक्षिमिति मां तत्त्वमखिलं लोकमात्म देवसमुद्वैवर्ध्यामि सुरासकैर्वैश्चैः प्राणधारकैः शाकं दिविज्ञातं दायासाम्यां भवेत् तत्र ज्योतिषां दुर्गमाख्यं महासुरन्तर्गा देवी दिविज्ञातं धर्मेण अवश्यति पुनश्चमिता भीमं रूपं कृत्वा हिमाचले मुनीनां तरान् कर्णान् तथा मां दुनिया सर्वे शोषन्ति नमर्मूर्तयः भीमादेवी दिविज्ञातं धर्मेण अवश्यति रुग्णात्रैलोक्ये महाबाधां कृष्णतां रामरूपं कृत्वा सङ्गीकीर्तं त्रैलोक्यजदावदेशामि महासुरम् ब्राह्मणति मां लोकस्था सर्वदा यदा बाधाधनमुतविशते गिरिशमशे पुराणसावणिकर देवीमात्मे देवासुरने मेघादशोत्सवसर्वन्द्रगार्पणोत्सवं दुर्दशोत्सवसीत्यानम् वेद्योदामसमप्रभां मृगपतिस्कन्दतां भीषणां कन्यामकरबालघेटविलसाभिरासेविदमस्तैशकृदासगतीठ विशिखाञ्चापं गुणं दर्शनं विभ्राणमलादकर्षितां दुर्गां त्रिनेत्रां भजे। ॐ देव्योवाच। अष्टम्यां चतुर्दश्यां नव्यां च एकचेतसश्रोषन्ति ये भक्त्या मम महन्तमुत्तमं नेतेषां दशतं गण्यते जावदपश्यन्ति नदार्थं च न विश्वोचरसुभयं दश दश भगवानराज न शस्त्राणत योगात् कदाचित् सम्भविष्यति तस्मान् मे तन्माहात्म्यर्तव्यसमाहिनैः श्रोतव्यं सदा परा भक्त्या। सम्यक् नित्यमायतने मम तद्भोजामि सा नित्यं तत्र मे गुलाम पुंसा माधुर शृण्वतां शान्तिक्रमणे सर्वत्र तथा स्वप्रदर्शकपीडासु महात्मं शृणुयान् मम स्वर्गाश्रमं यान्तुग्रपीडाय दारुणा दुःसमनुजने वेदर्शं सुसमनुजाय देवालय भूतान पालं शान्तिकारकभेदचरणामन्त्रीकरणमध्वं धर्वृत्तानामशेषणं बलहानिकरं परम्।